श्रीगुरुभ्यो नमः अथ योगो द्रोणं च भीष्मं च जयग्रथं च कर्णं तथापि तां त्वं जहिमा व्यतिष्ठा युध्यस्य जेता शिरणे सपत्नान् सञ्जय उवाच एतच्छ्रित्वा वचनं केशवस्य कृताञ्जलिर् सगद्गदं भीत भीत प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत् प्रश्नस्य अनुरज्यते रक्षांसि भीतानि दिशो सर्वे नमस्यन्ति च सिद्धसंघाः कस्माच्च तेनानमेरन्महात्मन् अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत् तत्परैयत् त्वमादिदेवः पुरुषः पुराणः विश्वस्य परं निधानं वेत्तासि वेद्यं च परञ्च धामा त्वयाततं विश्वमनन्तरूपा वायुर्यमोग्निर्वगुणः शशाङ्कः

हे कृष्ण हे यादव हे सखे के अजानता महिमानेद मैं प्रमादा प्रणये नापी यहांसत्क्रे विहारश्यासन भोजन थप्यच्छुत समक्षम तत्मे ताम प्रमेय येय प्रतिम प्रभा तस्मात् प्रणम्य प्रणिधाय कायं प्रसादयेत्वा महमेशमिध्यं पितैव पुत्रस्य सखेव सख्यहु प्रियप्रियाया रसिदेवसोडं अदृष्टपूरं ऋषितोस्मि दृष्ट्वा भयेन च प्रथितं मनोमे तदेव देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तं ग्रहस्थम् इच्छामि त्वां दृष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदम् न वेदयज्ञा न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्य आम्रलोके दृष्टुं त्वदन्येन कुरु प्रवीर माते कथा मा च विमूढभावो दृष्ट्वा रूपं घोरविदङ्गमेदं व्यपेकभिप्रीतमना पुनस्त्वम् तदेव मे रूपमिदं प्रपश्य सञ्जयौ उवाच इत्यर्जुनं वासुदेवस्ततोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्यवपुर्महात्मा मानुषं रूपम् जेता प्रकृतिं गतः श्री भगवान् वाच सुदुदर्शविदं रूपं दृष्टमानस्य यन् मम देवाुप्यस्य रूपस्य विज्ञं दर्शनकाङ्क्षिणः नाहं वेदयेन तपसा नदानेन च येज्यया शक्य एवं विदो कृष्टवानस्य यन् मम भक्त्या परमो मदभक्त संगवर्जितः निर्वैरा सर्वभूतेषु यस्मामि इति ओम ॐ तत्सदिते श्री मद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्री कृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः